भ्यो नमः। हरि ओम। यो दृश्यते सदानन्तनित्यव्यक्तचिदात्मना निर्दोषाखिल कल्याणगुणं वन्दे रमापतिम्। कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। व्यासाय भवनाशाय श्रीशाय गुणराशये हृद्याय शुद्धविद्याय नमो नमः। चित्रैपदैश्च गम्भीरैर्वाक्यैर्मानैरखण्डितैः गुरुभावं व्यञ्जयन्ती भातिश्री जयतीर्थवाक् अर्थकल्पितकल्पोऽयं प्रत्यर्थगतकेसरी व्यासतीर्थगुरुर्भूयात् तस्मदिष्टार्थसिद्धये। श्रीगुरुभ्यो नमः। हरि ओम्। अद्य तु मया तु एषः विषयः स्वीकृतः उपन्यासार्थं मिथ्यात्वविमर्शः इति। कुतः अयं विषयः स्वीकृतः इति प्रायशः प्रश्नः उदेति। मम तु पुस्तकं यत् समर्पितं दीलिट् उपाध्यर्थं स तु ग्रन्थः मिथ्यात्वानुमानखण्डनम् इति ग्रन्थः श्री मध्वाचार्यैः विरचितः। 10 प्रकरणेषु अन्यतमः ग्रन्थः मिथ्यात्वानुमानखण्डनग्रन्थः। तदुपरि मया तु जयतीर्थीयटीकाम् अनुसृत्य अपि च पद्मनाभतीर्थीयटीकां च अनुसृत्य तदुपरि टिप्पणीचतुष्टयोपरि विमर्शः कृतः। बहवः विचाराः तत्र आगच्छन्ति, परन्तु एतद् उपन्यासार्थं मिथ्यात्वविचारः मया तु स्वीकृतः। आधुनिककाले एवं रीत्या प्रश्नः भवति, खण्डनमण्डनपद्धतिः कुतः? तत्तु प्राचीनकाले एवम् आसीत्, परन्तु इदानीं तस्य आवश्यकता अस्ति वा न वा इति प्रश्नः उदेति। परन्तु एतद् वक्तुम् इच्छामि, भारतीयदर्शनेषु सर्वदा तु विमर्शशीलत्वं दृश्यते। सर्वथा तु विमर्शं कृत्वैव वस्तुनः स्वीकारः कर्तव्यः। श्रुत्युक्तानामपि विचाराणां तत्र विमर्शः भवेत्, तत्रापि विमर्शः भवेत्। श्रुतिप्रोक्तेषु अपि विमर्शः भवेत्। कुतः इति चेत् श्रुतीनां प्रामाण्यं न स्वीक्रियते वा इति नार्थः, किन्तु श्रुतीनां तात्पर्यं तत्रैव अस्ति वा इति निर्धारणार्थं। यतोहि वाक्यमेकम् उक्तं चेत् सर्वदा तत्र आपाततः दृश्यमानस्य अर्थस्यैव स्वीकारः कर्तव्यः इति लोकेपि वयं न अनुभवामः। तस्मात् कारणात् तस्य वाक्यस्य तात्पर्यं कुत्र अस्ति इति विचारः कर्तव्यः खलु। तस्मात् कारणात् तत्र विचारः सर्वत्र प्रवर्तते। उपपत्तिः युक्तिः इति यदुच्यते, निर्धारक लिङ्गानामपि तत्र प्रयोगः कर्तव्यः। श्रुतीनां तात्पर्यं कुत्र अस्ति इति। अतः एव प्राचीनानाम् एवं रीत्या पद्धतिः वर्तते, विचारः कर्तव्यः इति। यद्यपि खण्डनमण्डनम् इति तत्र खण्डनं मण्डनम् इति पदं तु किञ्चित् तत्र निन्दारूपेण इदानीं प्रयुक्तं वर्तते पदं, परन्तु तथा न आसीत् प्राचीनकाले इति वक्तुम् अहम् इच्छामि। खण्डनं नाम तत्र विश्लेषणमित्येव अर्थः। यथा वयम् एकं विषयं स्वीकृत्य अथवा यद् भोज्यं वा आहारं वा स्वीकृत्य तस्य खण्डनं नाम कथं तत्र विश्लेषणं कृत्वा तत्र यः उत्तमः अंशः वर्तते तस्यैव स्वीकारं कुर्मः भोजनार्थं, तद्वत् खण्डनं नाम निन्दा इति नार्थः, किन्तु विश्लेषणम् इत्यर्थः। अनालिसिस् इत्यपि कथ्यते। वेस्टर्न् फिलासफी मध्ये अनलिटिकल् अप्रोच् तथा सिन्थेटिक् अप्रोच् इत्यपि वर्तते। अनलिटिकल् अप्रोच् नाम विश्लेषणं, तस्यैव नामान्तरं खण्डनम् इति। सिन्थेटिक् अप्रोच् नाम समन्वयः इति वक्तुं शक्यते। एवं रीत्या सर्वेषामपि आचार्याणां दृष्टिः एवं रीत्या आसीत्। सर्वदा विषयस्वीकारकाले अस्माभिः विश्लेषणं कर्तव्यम्, अवश्यं कर्तव्यमेव। तदनन्तरं समन्वयः अपि क्रियते। अतः एव निन्दारूपेण एषा पद्धतिः न प्रवृत्ता इति सर्वप्रथमम् तत् वक्तुम् इच्छामि। किन्तु भारतीयदर्शनानाम् इतोपि अभिवृद्धिः भवेत् इति कारणादेव खण्डनमण्डनपद्धतिः तत्र प्रस्तुता, परन्तु विश्लेषणम् इति वयं तु चिन्तयामः। तदनन्तरं मिथ्यात्वस्य विमर्शः इत्यस्ति। मिथ्यात्वस्य विषये विमर्शः कर्तव्यो वा? यतोहि जगत् अस्वरसम्, अत्र तु दुःखसम्भिन्नसुखमेव वर्तते खलु। सर्वदा अस्माभिः सुखम् अनुभूयते चेत् तत्र दुःखसम्भिन्नत्वेन अनुभूयते। अस्य जगतः त्यागं कृत्वा उत्तरत्र मोक्षार्थं तत्र यत्नः कर्तव्यः इति सर्वेषां दार्शनिकानाम् आशयः खलु। तर्हि जगन्मिथ्या इत्यस्य उपरि
विमर्शस्य वा खण्डनस्य वा विश्लेषणस्य वा आवश्यकता अस्ति वा इति चेत् एवं वक्तुम् इच्छामि। मध्वाचार्यैः एवं रीत्या प्रतिपादनं कृतं। मिथ्यात्वं नाम किं जगतः इति सर्वप्रथमं तत्र चिन्तयित्वा तदनन्तरं यदि मिथ्यात्वं नाम दुःखसम्भिन्न सुखाश्रयत्वं यदि स्वीक्रियते चेत् द्वैतिनां वा विशिष्टाद्वैतिनां वा अद्वैतिनां वा तत्र विवादः न भवति, किन्तु समन्वयः भवति। अतः एवं रीत्या सर्वेपि दार्शनिकाः अङ्गीकुर्वन्ति अस्मिन् जगति दुःखसम्भिन्नं सुखं वर्तते, अपूर्णता। अतः एव जगति भवेमः, किन्तु मोक्षार्थं प्रयत्नं कुर्मः इति तत्र समन्वयः भवति। तर्हि विमर्शः कुत्र इति चेत् यदि मिथ्यात्वं नाम अनित्यत्वम् इति नोच्यते, अस्वारस्यम् इति नोच्यते, यद्वा दुःखसम्भिन्न सुखाश्रयत्वम् इति नोच्यते चेत् तर्हि तत्र विश्लेषणस्य आवश्यकता वर्तते। तस्मात् कारणादेव मध्वाचार्यैः स्वीये ग्रन्थे मिथ्यात्वानुमानखण्डनाख्ये मिथ्यात्वस्य विमर्शः क्रियते। तत्र मिथ्यात्वं नाम किम् इत्यत्र विस्तरेण न्यायमृतादिग्रन्थेषु एवं रीत्या वर्तते। मिथ्यात्वं नाम किम्? पंचपादिकारीत्या सदसत्त्वाधिकरणत्वरूप अनिर्वाच्यत्वं मिथ्यात्वम् इति वचनं वर्तते। अस्य मिथ्यात्वस्य तु द्वैतिभिः तत्र विमर्शः क्रियते। तस्योपरि सदसत्त्वामधिकरणत्वमेव मिथ्यात्वं, तदेव अनिर्वचनीयत्वं नाम सदसद्भिन्नत्वम् इत्युच्यते चेत् अत्र तु प्रश्नः उदेति। विचारं तत्र कृत्वा तदनन्तरं वयमपि द्वैतिनः अपि वदामः अनित्यत्वे पर्यवसानं भवेत्, अस्वारस्ये पर्यवसानं भवेत्, जगतः अपूर्णत्वे पर्यवसानं भवेत्, तदङ्गीकुर्मः। तस्मात् कारणात् सदसद्भिन्नत्वम् इति यदुक्तं तस्योपरि प्रश्नः भवति। सदसत्त्वामधिकरणत्वम् इत्यस्य कः अर्थः? अनिर्वचनीयत्वं नाम किं? सदसद्भिन्नत्वं, सदसत्त्वामधिकरणत्वं यद्वा इति पञ्चपादिकायां प्रतिपादितं वर्तते। परन्तु सदसत्त्वामधिकरणत्वम् इत्यत्र सत्त्वामधिकरणत्वे सति असत्त्वामधिकरणत्वं मिथ्यात्वम् इति वक्तव्यम्। परन्तु अस्योपरि विमर्शः कर्तव्यः। सत्त्वं नाम किम्? सत्त्वं नाम किम् इति प्रश्नस्योपरि उत्तरम् एवं रीत्या वक्तव्यम्। ब्रह्म सत्यम् इति यद् घोषितं, ब्रह्मणि विद्यमानं यत् सत्त्वं वर्तते तादृशं सत्त्वं जगति नास्ति। सत्त्वं तत्र धर्मः न इति अन्यो विचारः। ब्रह्मणि सत्त्वं धर्मः न, किन्तु स्वभाव एव इति भिन्नो विचारः। परन्तु ब्रह्मणि यत् सत्त्वं वर्तते तत् जगति न वर्तते। असत्त्वामधिकरणत्वम् इत्यस्य कः अर्थः? असत्त्वं जगति न वर्तते इति एवं रीत्या आशयः। सत्त्वं कुतः जगति न वर्तते इति चेत् सत्त्वस्य लक्षणम् एवमस्ति, त्रिकालाबाध्यत्वम् इति। कालत्रयेपि यस्य तु बाधा न भवति तदेव सत्। उदाहरणार्थं ब्रह्म सर्वदा वर्तते, ब्रह्म नास्ति इति वक्तुं न शक्यते। यतोहि ब्रह्मणः प्रत्यगात्मरूपत्वम् अङ्गीकृतम् अद्वैतदर्शने। तत्र सर्वदा अहमस्मि अहमस्मि इत्येव अनुभवः वर्तते। यद्वा आत्मनः स्वप्रकाशत्वात् सर्वदा प्रकाशरूपेण तस्य स्थितिः अङ्गीकृता एव। तस्मात् कारणात् ब्रह्म नास्ति यद्वा न भविष्यति न आसीत् इति वक्तुं न शक्यते, व्याहतिर्भवति। तस्मात् कारणात् तत् सत्। त्रिकालाबाध्यत्वं तर्थसत्त्वं। जगति तु त्रिकालाबाध्यत्वं नास्ति, किन्तु बाध्यत्वमेव अस्ति। कदा इति चेत् यदा तु वेदान्ताध्ययनानन्तरं ब्रह्मज्ञानं जायते चेत् तदा तु जगन्नास्ति इति अनुभवः भवति। नासीत् नास्ति न भविष्यति इत्येव भवति इति तेषाम् आशयः। तस्मात् कारणात् सत्त्वं जगति नास्ति। प्रमाणं किम् इति चेत् नेह नानास्ति किञ्चन इत्येव तत्र श्रुतिप्रमाणम्। अपि च अनुमानमपि वर्तते इति अभिमतं मिथ्या दृश्यत्वात् यदित्थं तत्तथा यथा सम्प्रतिपन्नम् इति चित्सुकोक्तमपि अनुमानं वर्तते। तत्र सत्त्वं नास्ति जगति इति। असत्त्वं वर्तते वा तर्हि इति चेत् असत्त्वमपि नास्ति इत्युच्यते। यतोहि प्रतीयते जगत् प्रतीयते। जगति विद्यमानेषु वस्तुषु तत्र कार्यनिर्वाहकत्वम् अस्ति, अर्थक्रियाकारित्वम् इति यद्युच्यते तदस्ति। घटेन जलायनेन भवति, पटेन तु देहस्य आच्छादनं भवति। एवं तत्र
स्वोचित अर्थक्रियाकारित्वं पदार्थेषु वर्तते इति कारणात् श्रूयते खलु? श्रूयते वा? श्रूयते वा? महोदय श्रूयते। एवं च असत्त्वं जगति मास्तु, परन्तु कुतः सत्त्वस्य परित्यागः? बाध्यत्वात् इति वक्तव्यं। परन्तु एवं रीत्या सत्त्वाधिकरणत्वमपि वर्तते जगति, असत्त्वामधिकरणत्वमपि वर्तते इति यदि उक्तं चेत् तत्र अनुपपत्तिः दृश्यते, व्याहतिः भवति। व्याहतिर्नाम विरोधः। यथा सत् परस्पर विरोधः एव वर्तते। यत् सत् तद् असत् न, यद् असत् तत् सन्न। एवं च सत्त्वासत्त्वयोः परस्पर विरह रूपत्वं वर्तते। सत्त्वाभाव एव असत्त्वम्, असत्त्वाभाव एव सत्त्वम् इति। एवं च परस्पर विरह रूपत्वात् यद्वा परस्पर विरह व्यापकत्वात् यदा यदा यत्र यत्र सत्त्वाभावः तत्र तत्र असत्त्वं, यत्र यत्र असत्त्वाभावः तत्र तत्र सत्त्वम्। एवं रीत्या एव व्याप्तिः दृष्टा। सत्त्वाभावः शशविषाणे वर्तते, तत्र असत्त्वं वर्तते। असत्त्वाभावः ब्रह्मणि वर्तते, तत्र सत्त्वमेव वर्तते। तस्मात् कारणात् यदि सत्त्वाभावः जगति तत्र उक्तश्चेत् असत्त्वस्य प्राप्तिर्भवति, पुनः प्राप्तस्य असत्त्वस्य निषेधे प्राप्तस्य निषेधेन व्याहतिर्भवति। अपि च असत्त्वामधिकरणत्वम् उक्तं चेत् तत्र असत्त्वं नास्ति इत्यनेन सत्त्वस्यैव प्राप्तिर्भवति। प्राप्तस्य सत्त्वस्य पुनः पुनः निषेधः कृतश्चेत् व्याहतिर्भवति इति तत्र दोषः प्रदर्शितः मध्वाचार्यैः। व्याहतिः विरोधः भवति। एवं रीत्या तत्र दोषप्रदर्शनम् इत्यत्र पुनः मया तु एवं रीत्या उच्यते। दोषप्रदर्शनं नाम एतस्युपरि विचारः कर्तव्यः। अनित्यत्वे तात्पर्यं भवेत्, जगतः अनित्यत्वे अस्वारस्य अपूर्णत्वे तात्पर्यं भवेत्, परन्तु सत्त्वामधिकरणत्व असत्त्वामधिकरणत्व रूप धर्मद्वय वैशिष्ट्यं मास्तु इत्येव आशयः। दोषशब्देन एवं रीत्या एव अस्माभिः अर्थानुसन्धानं कर्तव्यम्। एवं रीत्या प्रथमं तावत् मिथ्यात्वस्य विमर्शवेलायां व्याहतिः इति तत्र दोषः। अतः एव अनिर्वचनीयासिद्धेः अप्रसिद्धविशेषणः इति अपरदोषः अपि उच्यते। यदि सत्त्वाभाव असत्त्वाभाव सत्त्वाभाव विशिष्ट असत्त्वाभावः इति तदेव मिथ्यात्वमिति यदि स्वीक्रियते चेत् पुनः तत्र अप्रसिद्धिः। यतोहि लोके सत्त्वाभावः दृश्यते तुच्छे शशविषाणादिषु, असत्त्वाभावः दृश्यते ब्रह्मणि, सत्त्वाभाव विशिष्ट असत्त्वाभावः इत्यत्र कुत्रापि न दृश्यते। अतः एव अप्रसिद्धविशेषणता साध्यस्य अप्रसिद्धिर्भवति चेत् अनुमानं तत्र साधयितुं न शक्यते, तं साधयितुं न शक्यते। उदाहरणार्थं पर्वते वह्निर्वर्तते इति साधयितुं शक्यते, अन्यत्र वह्निः दृष्टश्चेत्। यदि काञ्चनमयवह्निः न दृष्टश्चेत् पर्वतः काञ्चनमयवह्निमान् धूमात् इति यदि प्रयोगः कृतश्चेत् तत्र यथा अप्रसिद्धविशेषणता इति दोषः उक्तः तार्किकैः, एवं रीत्या सत्त्वाभाव विशिष्ट असत्त्वाभावरूपधर्मः एवं मिथ्यात्वम् इति उक्तं चेत् तत्र अप्रसिद्धविशेषताख्यदोषः भवति। अपि च अर्थान्तरता अपि स्यात्। अर्थान्तरता नाम यः उद्देशः वर्तते, उद्देश्य सिद्धिमन्तर पक्षे साध्यपर्यवसानम् अर्थान्तरता। आशयः कः इति चेत् सत्त्वाभाव असत्त्वाभाव रूपधर्मद्वयस्य वा सत्त्वाभाव विशिष्ट असत्त्वाभावस्य वा साधनं कर्तव्यमिति आशयः। परन्तु यदि अनिर्वचनीयत्वं जगति वर्तते, सत्त्वाभाव विशिष्ट असत्त्वाभावत्वं यद्वा सत्त्वाभाव सत्त्वाभाव धर्मद्वयं वर्तते इति उक्तं चेत् अर्थान्तरता स्यात्। कुतः इति चेत्
जगत् ब्रह्मवत् सत्यं स्यात्, सत्यमपि स्यात्, सत्यत्वपक्षेऽपि एतद् लक्षणं संगच्छते। कथम् इति चेत् ब्रह्मणि एव वयं तु अवलोकयामः। ब्रह्मणि असत्वं वर्तते वा? न वर्तते। ब्रह्म असन्न, असत्वं न वर्तते। अतः असत्वाभावः तत्र वर्तते। सत्वं वर्तते वा इति चेत् सत्वाक्यधर्मः निर्धर्मकब्रह्मणि नाङ्गीकृतः। एवं च सत्वाक्यधर्मस्य अभावः वर्तते ब्रह्मणि। अतः सत्वाभावोऽपि वर्तते ब्रह्मणि, असत्वाभावोऽपि वर्तते ब्रह्मणि, परन्तु ब्रह्म मिथ्या इति भवति वा? न भवति। सत्वाभावसत्त्वेऽपि असत्वाभावस्य विद्यमानत्वेऽपि यथा ब्रह्म सत्यमेव भवति, सद्रूपमेव भवति, सत्स्वभाव एव भवति, तद्वत् जगदपि सत्यमेव स्यात् खलु। यतोहि जगति असत्वं नास्ति, असत्वाभावः वर्तते, अंगीकृतः अयं विषयः। सत्वाभावः वर्तते इति उक्तत्वेपि सत्स्वरूपत्वमस्तु जगतः। जगति सत्वाक्यधर्मः मास्तु नाम, परन्तु जगतः सत्स्वरूपत्वमेव अस्तु ब्रह्मवत्। द्वैतिनां तु हानिर्न भवति, द्वैतपक्षस्य हानिर्भवति न भवति इति अर्थान्तरताख्यदोषः अपि भवति। अपि च अनुमानं कथं वर्तते, मिथ्यात्वानुमानम् इति द्रष्टव्यम्। विमतं मिथ्या दृश्यत्वात् इति अनुमानं। मिथ्या इत्यनेन सत्वाभाव असत्वाभावरूप धर्मवत्, धर्मद्वयवत् इत्यर्थः। तत्र अंशे सिद्धसाधनता इति कश्चित् दोषः भवति। कथं भवति इति चेत् उदाहरणं, प्रसिद्धम् उदाहरणं तावत् पर्वतः वह्निपाषाणो भयवान् धूमात् इत्यत्र पर्वते पाषाणवत्वं तु ज्ञायते एव, केवलं वह्निमत्वं साध्यताम्। कुतः पाषाणवत्वम्? कुतः तस्य साधनं? तस्मात् कारणात् इच्छा अस्ति इति अन्य विचारः। कुतः इच्छा इत्यपि प्रश्नः उदेति। यतोहि तत्र पाषाणवत्व वैशिष्ट्य पुरस्सरं तत्र वह्निमत्व साधनमिति तत्र प्रयोजनं किमपि नास्ति। तद्वदेव अत्रापि विमतं मिथ्या इत्यत्र सत्वाभाव असत्वाभाव धर्मद्वयवत्वं वर्तते जगति इति उक्तं चेत् सत्वाभावमेव साध्यताम्। कुतः असत्वाभावः साधनीयः? यतोहि असत्वाभावः अंगीकृतः एव। जगति असत्वं नास्ति इति वयं तु अंगीकुर्मः। द्वैतिनः, नैयायिकाः सर्वे तु अंगीकुर्वन्ति खलु। तर्हि केवलं सत्वाभावस्यैव तत्र साधनं कर्तुं शक्यते। अतः असत्वाभावांशस्य त्यागः कर्तव्यः इति अंशे सिद्धसान्तादोषः प्रदर्शितः। अपि च दृष्टान्ते साध्यवैकल्यमपि भवति। दृष्टान्तः कः इति चेत् शुक्तिरजतमेव तत्र उदाहरणं दृष्टान्तः। शुक्तिरजते दृश्यत्वमपि वर्तते हेतुः, अपि च साध्यं सत्वाभाव असत्वाभावरूप धर्मद्वयमपि शुक्तिरजते वर्तते इत्युक्तमस्ति मूलानुमाने। कथमिति चेत् तत्र शुक्तिरजतं प्रतीयते, अतः एव प्रातिभासिकसत्त्वं तत्र अङ्गीक्रियते, किञ्चित् स्वरूपवत्त्वं प्रातिभासिकमेव रजतं तत्र जायते, अतः तत्र असत्त्वं नास्ति, असत्त्व अनधिकरणत्वमेव वर्तते। सत्त्वमपि नास्ति, कुतः इति चेत् उत्तरत्र बाधः भवति। नेदं रजतं किन्तु शुक्तिरेव इयम् इति बाधः भवति। बाध्यत्वात् सत्त्वं नास्ति, प्रतीयमानत्वात् असत्त्वमपि नास्ति इति तत्र सत्त्वाभाव असत्त्वाभाव धर्मद्वयं शुक्तिरस्ते वर्तते इति दृष्टान्तप्रदर्शनं कृतं। परन्तु एतस्य उपरि पुनः आक्षेपः भवति, तत्र साध्यं नास्ति। कुतः इति चेत् सत्त्वाभावः तत्र अस्तु, अवश्यम् अङ्गीकुर्मः। उत्तरत्र बाधात् नेदं रजतं किन्तु शुक्तिका एव इति बाधबुद्धेः तत्र जायमानत्वात् अवश्यं तत्र सत्त्वं नास्ति इति वयम् अङ्गीकुर्मः। परन्तु असत्त्वं नास्ति इति नाङ्गीकुर्मः। असत्त्वमेव तत्र अस्ति। कथम् असत्त्वमस्ति इति चेत् अस्माकम् अनुभवः एव प्रमाणम्। अस्माकम् अनुभवः उत्तरत्र कथं भवति? बाधकाले अस्माकम् अनुभवः एवं वर्तते, शुक्तिरेव इयं, परन्तु एतावत् कालपर्यन्तं मया तु असदेव रजतं तत्र दृष्टम्, असदेव रजतं प्रत्यभात् इत्येव तत्र अनुभवः इति मध्वाचार्याणाम् आशयः। एवं च तत्र अनुभवानुसारेण तत्र असत्त्वमेव वर्तते, अतः असत्त्व अनधिकरणत्वं तत्र नास्ति। अतः सत्त्वानधिकरणत्व असत्त्वानधिकरणत्वरूप धर्मद्वयं तत्र नावर्तते इति कारणात्
दृष्टान्ते साध्यं नास्ति इति साध्यवैकल्यम् इति दोषः। ननु तत्र प्रतीयमानत्वात् कथं तत्र असत्वं, किम् असत् प्रतीयते वा इति चेत् तत्र महान् विचारः प्रवृत्तः। असदपि दृश्यते। असत् दृश्यते वा इति चेत् दृश्यते। यथा दृश्यते चेत् सदैव भवेत् इति यथा नियमः नास्ति, तर्हि दृश्यते चेत् तद् असत् न भवेत् इत्यपि नियमः नास्ति। असदपि दृश्यते। कथं दृश्यते इति चेत् तत्र दोषवशात् दृश्यते। तर्हि असत् अस्ति वा इति चेत् अस्ति इति कथं वक्तुं शक्यते? असत् इति नामनिर्देशेनैव ज्ञायते तन्नास्ति इति, परन्तु अविद्यमानानामपि दृश्यमानत्वं वर्तते। तत्र तु प्रमाणप्रमितत्वम् इति नाङ्गीकुर्मः। दोषजन्य भ्रान्तिविषयत्वं, भ्रान्तेः अयथार्थज्ञानत्वं कथम्? असद्विषयकत्वादेव खलु। अतः ज्ञाने असदपि विषयः भवितुम् अर्हति। तत्र दृश्यते चेत् दोषवशात् तथा दृश्यते इत्येव अर्थः। तस्मात् कारणात् असत्त्वमेव तत्र वर्तते इति इतोपि तत्र विचारः प्रवर्तते एव, परन्तु साध्य दृष्टान्ते साध्यवैकल्यं भवति इति दोषः प्रदर्शितः। एवं रीत्या प्रथममिथ्यात्वलक्षणस्योपरि, नाम पञ्चपादिकोक्त मिथ्यात्वलक्षणस्योपरि एवं रीत्या विमर्शः कृतः। अपरमपि लक्षणं वर्तते। प्रतिपन्नोपादौ त्रैकालिकनिषेधप्रतियोगित्वं मिथ्यात्वम् इति अपरं लक्षणं। तत्र विवरणोक्तं लक्षणम् एतत्। प्रतिपन्नोपादौ त्रैकालिकनिषेधप्रतियोगित्वमेव मिथ्यात्वम्। कः आशयः इति चेत्, शुक्तिरजते वयं तु लक्षणसमन्वयं कुर्मः। प्रतिपन्नोपाधिः नाम शुक्तिः। यत्र प्रतीयते रजतं तत्र प्रतिपन्नोपाधौ रजतं दृश्यते, परन्तु तत्र रजतं नास्ति नासीत् न भविष्यति। तस्मात् कारणात् त्रैकालिकनिषेधस्य प्रतियोगित्वम् आरोपितरजते वर्तते। तस्मात् कारणात् तत्र प्रतिपन्नोपाधिस्थ त्रैकालिकनिषेधप्रतियोगित्वं तत्र वर्तते। प्रतिपन्नोपाधिस्थत्वं तत्र त्रैकालिकनिषेधे विशेषणतया अन्वेति। तत्प्रतियोगित्वं नाम मिथ्यात्वं, तत्प्रतियोगित्वं शुक्तिरस्ते वर्तते। एवं रीत्या जगदपि यत्र प्रतीयते ब्रह्मणि, ब्रह्मैव तत्र आश्रयः, तत्र जगन्नास्त्येव, नास्ति नासीत् न भविष्यत्येव, केवलं भासते इति तात्पर्येण प्रतिपन्नोपादौ त्रैकालिकनिषेधप्रतियोगित्वं मिथ्यात्वं, तादृशं मिथ्यात्वं जगति अपि वर्तते इति साधनार्थम् एवं रीत्या लक्षणं निरूपितं वर्तते। एतस्योपरि अपि विमर्शः कर्तव्यः चेत् तत्र प्रतिपन्नोपादिष्ट त्रैकालिकनिषेधः इति यः अभावः उक्तः, अभावाख्यपदार्थः प्रतिपन्नोपादिस्थ त्रैकालिकनिषेधः नाम अत्यन्ताभावः, सः अभावः पारमार्थिको वा व्यावहारिको वा प्रातिभासिको वा यद्वा तुच्छं वा असत् वा इति एवं रीत्या विकल्पः शक्यते। विकल्पं कुर्मः। विकल्पानुसारेण अन्यतमपक्षः स्वीकर्तव्यः एव। यतोहि यत्किमपि पारमार्थिकं वा भवेत्, व्यावहारिकं यद्वा प्रातिभासिकं यद्वा तुच्छं, न तु एतत् चतुष्टय भिन्नत्वं यस्य कस्यापि अद्वैतवेदान्तरीत्या एव। तस्मात् कारणात् तत्र प्रतिपन्नोपादिस्थ त्रैकालिकनिषेधः अत्यन्ताभावः यः उक्तः लक्षणे, स तु अभावः पारमार्थिको वा इति प्रथमः विकल्पः। यदि सः अभावः पारमार्थिकः इति यदि उच्यते तर्हि अद्वैतपक्षस्य हानिर्भवति। यतोहि अद्वैते ब्रह्म सत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः इति कारिका श्रूयते। ब्रह्मैव सत्यम् इति तात्पर्यं खलु, ब्रह्मैव तत्र पारमार्थिकं सत् इति तात्पर्यम्। यदि तत्र प्रतिपन्नोपादिस्थ त्रैकालिकनिषेधस्य पारमार्थिकत्वम् अङ्गीक्रियते चेत् सत्यद्वयस्य अङ्गीकारः स्यात्। ब्रह्म तु एकं सत्यं, प्रतिपन्नोपादिस्थ त्रैकालिकनिषेधः अत्यन्ताभावः अन्यः, तदपि सत् इति स्यात्। एवञ्च सत्यद्वयस्य अङ्गीकारेण अद्वैतपक्षस्य हानिर्भवति, अद्वैतहानिः इति दोषः। तर्हि पारमार्थिकत्वं स्वीकर्तुं न शक्यते। ननु तत्र नहि तथा न त्रैकालिकनिषेधस्य ब्रह्मस्वरूपत्वम् उच्यते। अभावरूपधर्माः नाद्वैतं निघ्नन्ति इति मण्डनमिश्रोक्तवाक्यानुसारेण अत्यन्ताभावस्य वयं तु ब्रह्मस्वरूपत्वम् अङ्गीकुर्मः। तस्मात् कारणात् ब्रह्मणः पारमार्थिकं सत्त्वं सत्स्वभावत्वम् अत्यन्त प्रतिपन्नोपादिश्च त्रैकालिकनिषेधेऽपि वर्तते।
अद्वैतः हानिर्न भवति यतोहि ब्रह्म अभिन्नत्वात् ब्रह्म व्यतिरिक्त द्वितीय सत्पदार्थाङ्गीकारे एव अद्वैतपक्षस्य हानिः परन्तु ब्रह्मस्वरूपत्वम् अङ्गीकृतं चेत् न हानिः न कापि अनुपपत्तिः इति प्रश्नः उदेति चेत् तस्योपरि अपि विमर्शः कर्तव्यः यदि प्रतिपन्नोपादिष्टत्रैकालिकनिषेधस्य अत्यन्ताभावस्य ब्रह्मस्वरूपत्वम् अङ्गीक्रियते चेत् पुनः व्याहतिर्भवति ब्रह्म तु अधिष्ठानतया भ्रमकाले निश्चितं प्रतिपन्नोपादिष्टत्रैकालिकनिषेधस्तु आरोपावसरे न निश्चितः अतः ब्रह्मणः अधिष्ठानत्वेन निश्चितत्वम् अत्यन्ताभावस्य अनिश्चितत्वम् ब्रह्मणः स्वप्रकाशत्वम् अत्यन्ताभावस्य अस्वप्रकाशत्वम् अपि च ब्रह्मस्य निरुपाधिकत्वम् किञ्चित् अघटितत्वम् अखण्डत्वम् अत्यन्ताभावस्य तु प्रतियोगि संसर्गादि घटितत्वम् तस्मात् कारणात् विरुद्ध धर्म समावेश प्रसंगात् उक्तस्य प्रतिपन्नोपादिष्ट त्रैकालिक निषेधस्य ब्रह्मस्वरूपत्वम् अङ्गीकर्तुं न शक्यते अतः पारमार्थिकत्वं यदि उक्तं चेत् तस्य अद्वैतहानिः अवश्यं भवत्येव इति प्रथमस्य विकल्पस्य विमर्शः यदि अत्यन्ताभावस्य उक्तस्य अत्यन्ताभावस्य प्रतिपन्नोपादिष्ट त्रैकालिक निषेधस्य व्यावहारिकत्वं यदि स्वीकृतं चेत् व्यावहारिकं सत् इत्यस्य कः अर्थः ब्रह्मज्ञानेन बाध्यते इत्येव अर्थः ब्रह्मज्ञानैक बाध्यत्वमेव व्यावहारिकत्वं ब्रह्मप्रमाण्येन अबाध्यत्वे सति ब्रह्मज्ञान बाध्यत्वम् एव व्यावहारिकत्वं तर्हि ब्रह्मज्ञानं यदा भवति तदा जगतः यथा बाधः भवति तद्वत् जगतः अभावः यः उच्यते प्रतिपन्नोपादिष्ट त्रैकालिक निषेधः अभावः अभावस्यापि बाधः स्यात् अभावस्य बाधः स्यात् इति चेत् इष्टापत्तिः इति वक्तुं न शक्यते यतोहि अभावस्य बाधे प्रतियोगिनः सत्वं सर्वदा लोके एवं रीत्या व्यवस्था वर्तते घटाभावस्य निवृत्तिश्चेत् घटप्रसक्तिः घटस्य निवृत्तिर्भवति चेत् घटाभावस्य प्रसक्तिः इत्येव लोके वर्तते भूतले घटः नास्ति इति चेत् घटाभावः वर्तते इत्येव आशयः भूतले घटाभावः नास्ति इति उक्तं चेत् घटः वर्तते इत्येव आशयः तर्हि प्रतिपन्नोपादिष्ट जगत्प्रतियोगिक अत्यन्ताभावस्य बाधः भवति चेत् तत् प्रतियोगिनः जगतः पारमार्थिकं सत्वं स्यात् पुनः अद्वैतस्य हानिर्भवति इति व्यावहारिकसत्वमपि उक्त प्रतिपन्नोपादिष्ट त्रैकालिक निषेधस्य स्वीकर्तुं न शक्यते प्रातिभासिकत्वं स्वीकुर्मः वा इति चेत् तर्हि कः अर्थः तात्पर्यं किं जातं भवति इति चेत् जगतः अभावः भवति परन्तु सः अभावः प्रातिभासिकः केवलं दृश्यते परन्तु जगतः अभावः तात्विकं न इति उक्तं स्यात् एवं रीत्या उक्तं चेत् इष्टापत्तिः द्वैतिनः अङ्गीकुर्मः द्वैतिभिः अङ्गीक्रियते कथमिति चेत् जगत् नास्ति इति प्रातिभासिकं तत्त्वमेतत् इति चेत् इष्टापत्तिः तर्हि जगत् वर्तते इत्येव तत्त्वं खलु जगन्नास्ति इत्यस्य प्रातिभासिकत्वे जगत् वर्तते सत् वर्तते इत्यस्य पारमार्थिकत्वं स्यात् तस्मात् कारणात् इष्टापत्तिः भवति अपि च प्रतिपन्नोपादिष्ट त्रैकालिक निषेधस्य प्रातिभासिकत्वे पुनः बाध्यत्वं यतोहि प्रातिभासिकत्वं नाम ब्रह्मज्ञानान्यज्ञानेन बाध्यत्वं तर्हि तस्य बाध्यत्वं तस्यापि निवृत्तिर् अङ्गीक्रियते तर्हि अभावस्य निवृत्तिरिति अङ्गीक्रियते तर्हि तत् प्रतियोगिनः जगतः सत्त्वमेव स्यात् इति विमर्शः क्रियते द्वितीयलक्षणस्योपरि च तृतीयं लक्षणं वर्तते ज्ञानत्वेन ज्ञाननिवर्त्यत्वं मिथ्यात्वम् इति कथं समन्वयः इति चेत् शुक्तिरजते लक्षणसमन्वयः शुक्तिरजतम् आरोपितं रजतं कदा निवर्तते इति चेत् यदा तु शुक्तिज्ञानं भवति इयं शुक्तिः इति तदा तु आरोपितस्य रजतस्य निवृत्तिर्भवति कथं भवति इति चेत् शुक्तिज्ञानेन भवति शुक्तिज्ञानेन आरोपितस्य रजतस्य निवृत्तिः एवं च ज्ञानेन निवृत्तिर्भवति आरोपितस्य रजतस्य तत्र ज्ञानत्वेन ज्ञाननिवृत्तिः इति कुतः इति चेत् तत्र उत्तरज्ञानेन पूर्वज्ञानस्य निवृत्तिः लोके दृष्टा परन्तु तावता तत्र असत्त्वमित्येव यद्वा मिथ्यात्वमित्येव पर्यवसानं न भवति खलु विभु आत्मविशेषगुणानाम् उत्तरोत्तराणां पूर्व आत्मविशेषगुणानां कृते तत्र निवर्तकत्वम् अङ्गीक्रियते एव तस्मात् कारणात् एवं रीत्या ज्ञाननिवर्त्यत्वम् इति उक्तं चेत् उत्तरज्ञाननिवर्त्यत्वं पूर्वज्ञानेपि वर्तते इति अर्थान्तरता स्यात् तदा एव परिष्कारः एव कृतः किमिति चेत् ज्ञानत्वेन ज्ञाननिवर्त्यत्वम् उत्तरज्ञानत्वेन निवर्त्यत्वं मास्तु किन्तु ज्ञानत्वेन निवर्त्यत्वमस्तु ज्ञानत्वेन ज्ञाननिवर्त्यत्वमस्तु इति परिष्कारः कृतः अस्योपरि अपि पुनः विमर्शः कर्तव्यः परन्तु अनुभवविरोधः भवति
शुक्तिज्ञानेन रजतं नष्टं गतम् इति अस्माकम् अनुभवो नास्ति। किन्तु शुक्तिज्ञानं यदा आगच्छति तदा तु अस्माभिः ज्ञायते रजतं नास्ति नासीत् न भविष्यति इति। निवृत्तिः इति पदं मास्तु। ज्ञानत्वेन ज्ञाननिवर्त्यत्वम् इत्यात्वम् इति निवृत्तिपदं तत्र मास्तु। केवलं तत्र उत्तरज्ञानेन बाधज्ञानेन आरोपितस्य असत्त्वं ज्ञायते। पूर्वमपि असदेव तत् रजतं, परन्तु असत् इति इदानीं ज्ञातं तावदेव। इदानीं तत् न असत् जातं नूतनतया। तस्मात् कारणात् ज्ञानत्वेन ज्ञाननिवृत्तिः इति पक्षः अपि स्वीकर्तुं न शक्यते। चतुर्थं लक्षणं तु स्वात्यन्ताभावाधिकरणे एव प्रतीयमानत्वं। यस्य पदार्थस्य यत्र भासमानत्वं वर्तते तत्रैव तस्य अभावः वर्तते इति पक्षः। यद्यपि द्वितीयलक्षणस्यैव विस्तृतिः वर्तते अत्र। स्वात्यन्ताभावाधिकरणे एव प्रतीयमानत्वं। यत्र प्रतीयते तत्रैव तदसत्, यत्र यत्र प्रतीयते तत्र तत्रैव असत्। यतोहि कथम् एवम् उक्तम् इति चेत् नैयायिकपक्षवैलक्षण्यसम्पादनार्थम् एवं रीत्या उक्तमस्ति। नैयायिकपक्षेऽपि आरोपितं रजतम् अत्र शुक्तिकायाम् असदेव, परन्तु अन्यत्र आपणे सत्। अतः प्रतीयमानं यद्वर्तते तदसतेव खलु अत्र इति नैयायिकपक्षानुसारेण अन्यथा ख्यातिपक्षे अन्तर्भावः भवेत्। परन्तु तद् निवारणार्थमेव तत्र विद्वद्भिः एवं रीत्या परिष्कारः कृतः। स्वात्यन्ताभावाधिकरणे एव प्रतीयमानत्वं। यत्र यत्र प्रतीयते तत्र तत्र तस्य अभावः वर्तते एव इति। नैयायिकपक्षवैलक्षण्यं सम्पाद्यते अनेन। कथमिति चेत् नैयायिकपक्षे यत्र यत्र प्रतीयते रजतं तत् सर्वत्र असत् इति नार्थः। शुक्तिकायामेव तस्य वा तस्य संसर्गस्य वा असत्त्वम् अङ्गीक्रियते, परन्तु तस्य आपणे तस्य वा तस्य संसर्गस्य वा असत्त्वं नाङ्गीक्रियते। परन्तु अद्वैतपक्षे यत्र यत्र प्रतीयते तत्र तत्र सर्वत्र असत्त्वम् इति नैयायिकवैलक्षण्यं सम्पादितं भवति। परन्तु अस्य लक्षणस्योपरि अपि पुनः पूर्वोक्तखण्डनानामेव अवकाशः भवति। स्वात्यन्ताभावाधिकरणे एव प्रतीयमानत्वम् इत्यत्र तत्र अभावः पारमार्थिकं वा व्यावहारिकं वा यद्वा प्रातिभासिको वा इति तत्र विकल्पः शक्यते। पारमार्थिकत्वे पुनः अद्वैतहानिः, व्यावहारिकत्वे बाध्यत्वात् तत् प्रतियोगिनः जगतः सत्त्वं स्यात्, प्रातिभासिकत्वेपि तथैव इति पूर्वोक्तखण्डनानामपि अत्रैव अन्वयः स्यात्। अन्तिमपक्षः सद्भिन्नत्वम् इति। सद्भिन्नत्वं मिथ्यात्वम् इति स्वीकुर्मः। यत् सत् न तन्मिथ्या इति स्वीकुर्मः इति चेत् असत्त्वप्राप्तिर्भवति। यतोहि सद्भिन्नत्वं सत् न जगत् सत् न इत्यस्य किं तात्पर्यं तत्र इति चेत् जगत् असत् इत्येव तात्पर्यं खलु। यतोहि असद्वैलक्षणम् इदानीं नोच्यते, तत् प्रथमं लक्षणम्। अस्मिन् लक्षणे तु केवलं तत्र सद्भिन्नत्वम् उच्यते, तर्हि सद्भिन्नं चेत् असत् स्यात्। असत्त्वम् अङ्गीकर्तुं न शक्यते, यतोहि तत्र बौद्धवैलक्षण्यम् अद्वैतग्रन्थेषु प्रदर्शितमेव। अतः तस्मात् कारणात् सद्भिन्नत्वम् इति मिथ्यात्वम् इति यदि उक्तं चेत् तर्हि सर्वथा असत्त्वप्राप्तिर्भवति इति लक्षणानां तत्र विमर्शः कृतः। तर्हि किं जगत् मिथ्या न वा इति चेत् उक्तरीत्या मिथ्यात्वं जगति नास्ति। तर्हि कीदृशं मिथ्यात्वं वर्तते इति चेत् मिथ्यात्वम् इति वदामो वा न वा जगति, परन्तु अनित्यत्वम् अवश्यं वर्तते। सत्यं सर्वं गच्छति, एतत् सर्वं न एकरूपेण तिष्ठति, सत्यम्। अपि च अस्वारस्यम् अर्ति जगति सर्वदा दुःखसम्भिन्न सुखम् अनुभूयते, अपूर्ण सुखम् अनुभूयते, विषयजन्य सुखम्, अपि च नैज सुखं नानुभूयते, आत्मसुखं नानुभूयते विषयजन्य सुखे विषयजन्ये। तत्र तस्मात् कारणात् अवश्यं तत्र जगतः त्यागः कर्तव्यः मुमुक्षुभिः, मोक्षार्थं प्रयत्नः कर्तव्यः इति तात्पर्येण यदि मिथ्यात्वम् उच्यते चेत् द्वैतिभिः स्वागतीक्रियते। तादृशं मिथ्यात्वम् इति तत्र पारिभाषिकं स्यात्। भवतु नाम, परन्तु जगति अनित्यत्वं वर्तते वा? तर्हि आकाशादिषु तन्न संगच्छते। भवतु नाम अस्वारस्यम् अपूर्णसुखप्रदायकत्वम् इति एवं रीत्या जगतः त्यागकर्तव्यः इति तात्पर्येण, मोक्षार्थं प्रयत्नः कर्तव्यः इति तात्पर्येण यदि पारिभाषिकं मिथ्यात्वम् उक्तं चेत् ननो हानिः इति द्वैतिनाम् आशयः। एवं रीत्या मिथ्यात्वस्य विमर्शं कृत्वा न केवलं तत्र खण्डनं, विश्लेषणं, तिराकरणम् इति नार्थः, एवं रीत्या वक्तव्यमिति तात्पर्यं मध्वाचार्याणां। जगतः अस्वारस्यम् उच्यतां। जगतः तु कल्पितत्वं मास्तु, सत्यत्वमेव, परन्तु अस्वारस्यम्, अपूर्णत्वं, त्याज्यत्वम् अस्तु। मोक्षसुखापेक्षया विषयजन्यसुखस्य अल्पत्वम् उच्यतां। तर्हि दर्शनशास्त्रस्यापि गतिर्भवति। वयं तु विषयजन्यसुखं तत्र त्यक्त्वा मोक्षार्थं प्रयत्नं कुर्मः।
एवं रीत्या मिथ्यात्वं पारिभाषिक मिथ्यात्वम् अङ्गीकृतं चेत् द्वैतिनमपि तत्र सम्मतिर्वर्तते इत्येव मिथ्यात्वविमर्शस्य उपसंहारः कर्तव्यः इति आशयं तत्र उक्त्वा अहं विरमामि विस्तरात्। इतोपि विचाराः तत्र वर्तन्ते, परन्तु तात्पर्यमेवमस्ति कल्पितत्वाख्य मिथ्यात्वं यदि उक्तं चेत् अङ्गीकर्तुं न शक्यते, किन्तु तादृशं कल्पितत्वं जगति मास्तु, दुःखसम्भिन्न सुखवत्वम् अस्तु, दुःखसम्भिन्न सुखप्रदायकत्वम् अस्तु, तावदेव अलम्। अतः सत्यं जगदेव, परन्तु विषयजन्य सुखप्रदायकत्वं वर्तते, तन्मास्तु। अस्माकं मोक्षार्थं वयं तु प्रयत्नं कुर्मः इति सर्वेषामपि दार्शनिकानां प्रवृत्तिः मोक्षमार्गे खलु। तस्मात् कारणात् मोक्षप्रवृत्त्यर्थमेव जगतः मिथ्यात्वं प्रतिज्ञातं खलु। तस्मात् कारणात् भवतु नाम जगतः तत्र मिथ्यात्व प्रतिज्ञा, परन्तु तादृशं मिथ्यात्वं पारिभाषिकं स्यात्, तत्र अस्वारस्यं स्यात्, कुत्र जगति विद्यमानस्य सुखस्य अस्वारस्यं स्यात्, तत् त्यक्त्वा वयं तु मोक्षार्थं प्रयत्नं कुर्मः इति तात्पर्यं स्यात् इति। मोक्षार्थं वयं सर्वे प्रयत्नं कुर्मः इत्येव तात्पर्यमस्ति मध्वाचार्याणाम् इति उक्त्वा विरमामि विस्तरात्। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणाय इति समर्पयामि। श्रीमध्वराजो विजयते, श्रीव्यासराजो विजयते।